नमः। अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्तायस्य इते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्। ह्यः तांत्रिकः क्लेशः जातः इति कृत्वा अस्माभिः कश्चित् क्लेशः अनुभूतः। अतः ह्यः मध्ये एव यत्र त्यक्तमासीत् तदारभ्य वक्तव्यम् इति चिन्तितम् अस्ति। तत्प्राक् कश्चित् प्रश्नः आगतः अस्ति, समीचीनः प्रश्नः सः। अतः तस्य उत्तरं यथामति उक्त्वा अनन्तरम् अग्रिमं भागं पश्यामः। अस्माभिः यत् वर्कशीट् दत्तमासीत् तत्र एकः प्रश्नः आसीत्, ब्रह्मणः विवर्ताः के इति। विकल्पाः चत्वारः दत्ताः आसन्। तत्र समीचीनम् उत्तरं किम् इत्युक्ते वियदनिलतेजोभवनयः इति तत्र उत्तरमासीत्। एकः विकल्पः अयमपि आसीत्, जीवादयः इति। यदि वयं कल्पतरुव्याख्यां पश्यामः तर्हि यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदम् इति पंक्तेः व्याख्यानावसरे कल्पतरुकाराः जीवादीनामपि ब्रह्मविवर्तत्वम् अस्ति इति लिखन्ति। अतः प्रश्नः भवितुम् अर्हति यत् ब्रह्मविवर्तत्वं जीवादीनामपि वर्तते किल, अतः इदमपि उत्तरं भवितुम् अर्हति इति एकः प्रश्नः कैश्चिदाचार्यैः पृष्टः वर्तते। अत्यन्तं युक्तः प्रश्नः इति कृत्वा मया अत्र तस्य समाधानार्थं यत्नः क्रियते। इदं तु सत्यं यत् कल्पतरुकारैः केवलं भूतानां ब्रह्मविवर्तत्वम् इति न मन्तव्यम्, अपि तु जीवानामपि ब्रह्मविवर्तत्वं वर्तते इति लिखितम् अस्ति। तत्र इयं पङ्क्तिरस्ति, अहं कल्पतरुपङ्क्तिमेव पठन् अस्मि। न केवलं भूतानां ब्रह्मविवर्तत्वम् अपि तु जीवानामपि चराचर शरीर उपाधिकानां तत्प्रतिबिम्बत्वेन तद्विवर्तता इति आह यतश्च इति। अनेन अस्माभिः इदमवगन्तुं शक्यते, जीवस्यापि ब्रह्मविवर्तत्वं कल्पतरुकाराणाम् इष्टं वर्तते। तर्हि ब्रह्मविवर्ताः के इति प्रश्नस्य वियदनिलतेजोभवनयः इति यथा समीचीनम् उत्तरं, तद्वत् जीवादयः इत्यपि समीचीनम् उत्तरं स्यात् इति आशंका। तत्र अहम् इदं वक्तुम् इच्छामि, तत्रैव कल्पतरुकारैः अथवा इति द्वितीयः विकल्पः उक्तः अस्ति। तत्रत्या पङ्क्तिः का अस्ति, अथवा भूतसृष्टिवत् भौतिकसृष्टेरपि हिरण्यगर्भद्वारा ब्रह्मैव कर्तृ इति अनेन उक्तम्। पश्यन्तु, अयं प्राचीनः संप्रदायः वर्तते। यद्वा अथवा इति द्वितीयः विकल्पः आरभ्यते चेत् किं तत्र बीजम् इति साम्प्रदायिकाः वदन्ति। सर्वव्याख्याविकल्पानां द्वयमिष्टं प्रयोजनं पूर्वत्र अपरितोषो वा विषयव्याप्तिरेव वा इति। एकं तु विषयस्य व्याप्तिः महती वर्तते इति कृत्वा व्याख्यान्तरस्य अवकाशः अस्ति, अथवा पूर्वस्मिन् व्याख्याने परितोषो नास्ति व्याख्याकर्तुः इति कृत्वा अथवा इति द्वितीयं विकल्पं सः वदति इति स्थितिः। सर्वव्याख्याविकल्पानां द्वयम् इष्टं प्रयोजनं पूर्वत्र अपरितोषो वा
विषयव्याप्तिरेव वा इति। प्रकृते किं जातम् इत्युक्ते अग्रे अग्रिमश्लोकस्य पातनिका संगतिः यदा कल्पतरुकारैरुच्यते तदानीं तैः लिखितं जगद्विवर्ताधिष्ठानत्वेन ब्रह्मणः सर्वकर्तृत्वम् उक्त्वा सर्वज्ञत्वम् इत्यादि पंक्तिरारभ्यते। अनेन अस्माभिः इदमवगन्तुं शक्यते ब्रह्मणः जगद्विवर्ताधिष्ठानत्वमेव तस्य विवक्षितम् अस्ति। जीवाः ब्रह्मविवर्ताः इत्यस्मिन् मते तेषामपि आग्रहो नास्ति। अतः यदा वयम् एतादृशं प्रश्नं कुर्मः ब्रह्मणः विवर्ताः के तदानीं साक्षात् प्रतीयमानम् उत्तरं वियदनिलतेजोभवनयः इति। किञ्च इदमपि अत्र अहं ज्ञापयितुम् इच्छामि। प्रायः आधुनिके काले कॉम्पिटिटिव एग्जाम्स् मध्ये नेट परीक्षायां वा बीएड एंट्रेंस मध्ये वा एतादृशाः प्रश्नाः भवन्ति। तत्र तैः आदौ एव सूचितं भवति यत् मोस्ट रेलेवेंट उत्तरम् अपेक्षितम् इति। इत्युक्ते कदाचित् अस्माकं प्रश्नः स्यात् इदमपि समीचीनम् इति भाति तदपि समीचीनम् इति भाति, किन्तु द्वयोर्मध्ये अत्यन्तं समीचीनं यत् अत्यन्तं युक्तं यत् तदेव उत्तरम् इति मनसि निधाय अस्माभिः तत् क्वश्चनेर् सा प्रश्नावलिः निर्मिता अस्ति इति कृत्वा तत्र वियदनिलतेजोभवनयः ब्रह्मणः विवर्ताः इति उत्तरं दत्तम्। किन्तु यैराचार्यैः अयं प्रश्नः कृतः ते अवश्यं सम्यक् कल्पतरुं पठित्वा एव इमं प्रश्नं कृतवन्तः इति महान् सन्तोषस्य विषयः अस्ति। इति एका जिज्ञासा मया यथामति वारणीया इति प्रयत्नः कृतः। इतः परं गतपाठे यत्र अस्माभिः अकस्मात् स्थगितमासीत् ततः अनुवर्तनं क्रियते। आदौ किं प्रचलदासीत् इति किञ्चिदिव निरूपयामि। आत्मानात्मनोः धर्मिणोः अध्यासः न संभवति इति पूर्वपक्षिणा उपपादितम्। तत्र कः हेतुः तेन उक्तः? अत्यन्तविलक्षणत्वात्। तमः प्रकाशयोः यथा परस्परम् अध्यासो न भवति अत्यन्तविलक्षणत्वात्, तद्वत् आत्मानात्मनोरपि परस्परम् अध्यासो न भवति इति पूर्वपक्षिणा उक्तम्। यस्मात् धर्मिणोः अध्यासो न भवति अत एव कारणात् तद्धर्माणामपि अध्यासो न भवति इति पूर्वपक्षिणा वक्तव्यम् अस्ति। किन्तु तत्र एका अवान्तर शंका आगता। धर्मिणोः अध्यासं विना अपि तद्धर्माणाम् अध्यासो भवितुमर्हति इति स्थलमेकं प्रदर्शितम्। रक्तस्फटिकः इति आरुण्यविभ्रमो भवति। जपाकुसुमगतं रक्तत्वं स्फटिकगततया प्रतीयते। अत्र इदम् अवगन्तव्यम्, जपाकुसुमं स्फटिकात् भिन्नम् इति भेदग्रहः अस्ति। धर्मिणोः परस्परं तादात्म्याध्यासो नास्ति। तथापि स्फटिकमणिः अतिस्वच्छत्वात् जपाकुसुमगतरक्तत्वस्य छायां गृह्णाति। अतः धर्मिणोः अध्यासं विनापि जपाकुसुमगतं रक्तरूपं स्फटिकगततया प्रतीयते इति स्थलम् उदाहृत्य पूर्वपक्षी किं चिन्तयति इत्युक्ते, मा भूद्धर्मिणोः अध्यासः तद्धर्माणां तु भवितुमर्हति। कथं भवितुमर्हति इत्युक्ते इदम् उदाहरणं तेन दीयते। अस्य उत्तरम् अस्माभिः चिन्त्यमानम् आसीत्। पूर्वपक्षिणा यत् स्थलं प्रदर्शितम् अस्ति तत्तु समीचीनमेव, किन्तु दार्ष्टान्तिके अत्र एकं चैट बॉक्स मध्ये मेसेज अस्ति, ध्वनिः सम्यक् न श्रूयते इति। अन्येषामपि इयं समस्या अस्ति वा? ध्वनिस्तु इदानीं श्रूयते। सम्यक् अस्ति। प्रायः नेट्वर्क् क्लेशः स्यात् तेषाम्। अस्तु अस्तु, अनुवर्तनं कुर्मः।
इदानीं किं वक्तव्यमस्ति? दृष्टान्तदार्ष्टान्तिकयोः वैषम्यम् अस्ति। दृष्टान्ते धर्मिणोः अध्यासं विनापि धर्माणाम् अध्यासो भवति इति सुष्ठु उपपादितं, किन्तु प्रकृते दार्ष्टान्तिके तन्न संभवति इति वक्तव्यम् अस्ति। कथम् इत्युक्ते तत्र एकः नियमः स्मर्तव्यः। रूपवतः रूपवति प्रतिबिम्बं संभवति। तर्हि आत्मनि विषयस्य प्रतिबिम्बो भवेत् चेत् आत्मनि रूपम् अपेक्षितम्। आत्मनः विषयेषु प्रतिबिम्बो भवेत् चेदपि आत्मनः रूपम् अपेक्षितम्। किन्तु आत्मा कीदृशः? अरूपः। न विद्यते रूपं यस्मिन् सः आत्मा अरूपः वर्तते। तर्हि अरूपे तस्मिन् आत्मनि विषयाणां प्रतिबिम्बो न भवति, तादृशस्य आत्मनः विषयेषु अपि प्रतिबिम्बो न भवति इति वस्तुस्थितिः। इदं बोधयितुं मया एकं वाक्यं पठ्यमानमासीत्, अयम् अभिसन्धिः इति। प्रायः अस्मिन्नेव स्थले अस्माकं विद्युत् क्लेशः जातः इति चिन्तयामि। पुनरपि पङ्क्तिं पठामि, प्रायः पङ्क्तिसमन्वयो भवति। इदमपि स्मरन्तु, तत्र पङ्क्तौ किञ्चित् शोधनम् अपेक्षितम् अस्ति। यदि अस्माभिः यत् प्रदत्तं तत् PDF फॉलो क्रियते तर्हि तत्र शोधनमस्ति। कदाचित् अन्यत् वर्जन् अन्यत् एडिशन् फॉलो क्रियते चेत् तत्र पाठः सुष्ठु स्यादपि, अहं तन्न जानामि। अस्माभिः यत् फॉलो क्रियते तत्र पङ्क्तिशोधनमस्ति। पश्यन्तु, पङ्क्तिः एतादृशी वर्तते। अयमभिसन्धिः रूपवद्धिद्रव्यम् अतिस्वच्छतया रूपवतो द्रव्यान्तरस्य तद्विवेकेन गृह्यमाणस्यापि छायां गृह्णीयात्। रूपवद्द्रव्यं रूपवतः द्रव्यान्तरस्य छायां प्रतिबिम्बं गृह्णाति। दार्ष्टान्तिके तु तथा नास्ति इति अग्रिमा पङ्क्तिः। चिदात्मा तु अरूपः विषयी न विषयं छायाम् उद्ग्राहयितुम् अर्हति। तत्र मुद्रितम् अस्ति विषयच्छायाम् उद्ग्राहयितुम् अर्हति इति, किन्तु शुद्धः पाठः कीदृशः? विषयं छायाम् उद्ग्राहयितुम् अर्हति। पश्यन्तु, मया तत्र ह्यः अपि उक्तमासीत्, तत् स्पष्टं न वा इति न जानामि इति कृत्वा पुनरुच्यते। दर्पणः मुखच्छायां गृह्णाति इति एकः प्रयोगः। अयमेव अर्थः मया प्रकारान्तरेण वक्तव्यः चेत् पश्यन्तु कीदृशं वाक्यं। दर्पणः मुखच्छायां गृह्णाति, मुखं दर्पणं स्वच्छायां ग्राहयति। तादृशः अयं प्रयोगः अस्ति। चिदात्मा तु अरूपः विषयी न विषयं छायाम् उद्ग्राहयितुम् अर्हति इति। इदानीं रूपवतः एव प्रतिबिम्बो भवति, रूपरहितस्य प्रतिबिम्बो न भवति इति वक्तुं प्रमाणीकर्तुं श्लोकवार्तिकं भट्टपादानाम् उदाह्रियते भामतीकारैः। यथाहुः शब्दगन्धरसानां च कीदृशी प्रतिबिम्बता इति। शब्दस्य गन्धस्य रसस्य वा प्रतिबिम्बो न भवति, रूपवतः रूपवति प्रतिबिम्बो भवति। तद्भिन्नस्य यस्मिन् रूपं नास्ति तस्मिन् प्रतिबिम्बो न भवति, तस्य अन्यत्र प्रतिबिम्बो न भवति। शब्दगन्धरसानां च कीदृशी प्रतिबिम्बता इति भट्टपादैः, कुमारिलभट्टपादैः श्लोकवार्तिके उक्तमस्ति। तथा च प्रकृते किमायातम् इत्युक्ते धर्मिणोः अध्यासं विना धर्माणाम् अध्यासो भवति इति यत् पूर्वपक्षिणा उक्तमासीत् दृष्टान्तपुरस्सरं, तत्र अस्माभिः उत्तरमुक्तम् आत्मनः अरूपत्वात् आत्मनि प्रतिबिम्बो न भवति, आत्मनः अपि प्रतिबिम्बो न भवति। तर्हि एका एव गतिः अवशिष्यते। आत्मधर्मः विषयगततया भासेत चेत् विषयधर्मो वा आत्मनि प्रतीयेत यदि, तर्हि एका एव गतिरवशिष्यते। धर्मिणोः परस्परं तादात्म्याध्यासः भवेत्। धर्मिणोः तादात्म्याध्यासः अस्ति चेदेव तद्धर्माणां तादात्म्याध्यासो भवितुम् अर्हति। किन्तु पूर्वोक्तप्रकारेण धर्मिणोः अत्यन्तविलक्षणत्वात्
तादात्म्याध्यासो न भवति इति कृत्वा तद्धर्माणां सुतराम् इतरेतरभावः नोपपद्यते इति भगवत्पादैः या पंक्तिरुक्ता तस्य व्याख्यानं भामतीकारैः क्रियते। पश्यन्तु, इयं या पंक्तिः इतः परं मया पठ्यते तत्र कानिचित् पारिभाषिकपदानि सन्ति, प्राचीनशैल्या लिखितम् इति कृत्वा प्रत्येकं पदस्य अर्थः अस्माभिः श्रद्धया ज्ञातव्यः अस्ति। पंक्तिं पठामि, अर्थं वदामि। तदिह पारिशेष्यात् विषयविषयिणोः अन्योन्यात्मसंभेदेनैव तद्धर्माणामपि परस्परसंभेदेन विनिमयात्मना भवितव्यम्। तौ चेद्धर्मिणौ अत्यन्तविवेकेन गृह्यमाणौ असंभिन्नौ असंभिन्नाः सुतरां तयोर्धर्माः स्वाश्रयाभ्यां व्यवधानेन दूरापेतत्वात् तदिदमुक्तं सुतरामिति। पश्यन्तु, तदिह पारिशेष्यात्, तस्मात् कारणात् पारिशेष्यात् एका एव गतिरवशिष्यते। धर्माणाम् अध्यासो भवेत् चेत् तत्र अस्माभिः गतिद्वयं चिन्तयितुं शक्यते। एकं तु धर्मिणोः अध्यासः भवति, तत ऊर्ध्वं तद्धर्माणां परस्परं विनिमयो भवति इति एका गतिः। अपरा गतिः का इत्युक्ते धर्मिणोः अध्यासो मास्तु, किन्तु दृष्टान्ते यथा धर्मिणोः अध्यासं विनापि प्रतिबिम्बं गृह्णाति स्म एकं धर्मी इति कृत्वा धर्माणाम् अध्यासो जातः, सा द्वितीया गतिः। द्वितीया गतिस्तु आत्मस्थलेनोपपद्यते इति एतावता उक्तं। तर्हि अवशिष्टा एका एव गतिः। का गतिः? तदिह पारिशेष्यात् विषयविषयिणोः अन्योन्यात्मसंभेदेनैव इति। पश्यन्तु, संभेदः इति पदमस्ति, प्राचीनप्रयोगः अयं। भेदः, संभेदः, असंभेदः इति एवं प्रयोगाः सन्ति। भेदः अस्माकं प्रसिद्धः अन्योन्याभावः। संभेदः इत्यस्य तादात्म्यम् इत्यर्थः। संभेदः इत्यस्य तादात्म्यं, भेदः इत्यस्य तादात्म्य अभावः, संभेदः इत्यस्य तादात्म्यम्, असंभेदः इत्युक्ते पुनरपि भेदः इति। नञ्द्वयं वर्तते, भेदः, संभेदः, असंभेदः इति। तर्हि पश्यन्तु, प्रकृते किं जातं? विषयविषयिणोः अन्योन्यात्मसंभेदेनैव तद्धर्माणां परस्परसंभेदेन विनिमयात्मना भवितव्यम्। अस्य कोऽर्थः? धर्मिणोः तादात्म्याध्यासेन एव तद्धर्माणामपि परस्परं विनिमयः भवितुम् अर्हति। तौ चेद्धर्मिणौ अत्यन्तविवेकेन गृह्यमाणौ असंभिन्नौ, असंभिन्नौ इत्यस्य इदानीं भिन्नौ इत्यर्थः। धर्मिणौ अत्यन्तविवेकेन गृह्यमाणौ, भिन्नत्वेन गृह्यमाणौ इति कृत्वा तयोरध्यासो न भवति चेत् असंभिन्नाः सुतरां तयोर्धर्माः निश्चयेन तद्धर्माणां परस्परं विनिमयः व्यत्यासः इतरस्य इतरत्र अवभासो न भवति। असंभिन्नाः सुतरां तयोर्धर्माः कुतः? स्वाश्रयाभ्यां व्यवधानेन दूरापेतत्वात्। धर्माणां परस्परम् अध्यासो भवेत् चेत् धर्मस्य आश्रयः यः धर्मी, तयोः धर्मिणोः परस्परम् अध्यासो भवेत्, किन्तु स्वाश्रयत्वेन अभिमतौ यौ तयोर्व्यवधानं तादात्म्याध्यासो नास्ति चेत् तद्धर्माणामपि परस्पर विनिमयः न भवति। स्वाश्रयाभ्यां व्यवधानेन दूरापेतत्वात् तदिदमुक्तं सुतराम् इति। एवं रूपेण सुतराम् इति पदस्य यद्धर्मिणोरध्यासो न भवति, अतः सुतरां तद्धर्माणाम् अध्यासो न भवति इति भगवत्पादैरुक्तम्। इदानीं तत्र केषाञ्चित् पदानाम् अर्थः उच्यते। पश्यन्तु, अस्माकम् अध्यासभाष्यपङ्क्तिः कीदृशी आसीत्? युष्मदस्मत्प्रत्ययगोचरयोर्विषयविषयिणोस्तमः प्रकाशवद्विरुद्धस्वभावयोः इतरेतरभावानुपपत्तौ सिद्धायां तद्धर्माणाम् अपि सुतराम् इतरेतरभावानुपपत्तिः इत्यतः अस्मत्प्रत्ययगोचरे विषयिणी चिदात्मके युष्मत्प्रत्ययगोचरस्य विषयस्य तद्धर्माणां च अध्यासः तद्विपर्ययेण इति अस्ति। इदानीं तद्विपर्ययेण इत्युक्ते विषयविपर्ययेण इत्यर्थः। पश्यन्तु, प्राक्किमुक्तम्? आत्मनि विषयस्य तद्धर्माणां च अध्यासो न भवति। तद्विपर्ययेण इत्युक्ते विषये
आत्मनः तद्धर्माणां च अध्यासो न भवति इति एतावती विवक्षा वर्तते। तद्विपर्ययेण इति विषयविपर्ययेण इत्यर्थः। इतः परं तद्विपर्ययेण विषयिणस्तद्धर्माणां च विषये अध्यासः मिथ्येति भवितुं युक्तम्। अध्यासः मिथ्या इति भवितुं युक्तम् इति पंक्तिरस्ति। अत्रत्य मिथ्यापदस्य अर्थः उच्यते। मिथ्या शब्दः अपन्नववचनः। अत्र किञ्चित् जागरिया अपेक्षिता। मिथ्या शब्दः द्व्यर्थः वर्तते। मिथ्या शब्दस्य अर्थद्वयं वर्तते। मिथ्या शब्दः अनिर्वचनीयतावचनोऽपि भवति, मिथ्या शब्दः अपन्नववचनः अपि भवति। पश्यन्तु, अध्यासो मिथ्या इति पूर्वपक्षः वर्तते। यदि अत्र मिथ्यात्वं नाम अनिर्वचनीयत्वं तर्हि अध्यासो मिथ्या इत्यस्य अध्यासः अनिर्वचनीयः इति अर्थः स्यात्। अध्यासः अनिर्वचनीयः इति पूर्वपक्षो वा? अयं तु अद्वैतिनां सिद्धान्तः खलु। अतः अत्र अध्यासः अनिर्वचनीयः इति अर्थः न विवक्षितः अस्ति, किन्तु अध्यासः न भवति, अध्यासः न उपपद्यते, अध्यासस्य अपन्नुतिः क्रियते, अध्यासो न संभवति इति उच्यते। अतः प्रकृतस्थले केवलम् अस्मिन् वाक्ये अध्यासो मिथ्येति भवितुं युक्तम् इति वाक्ये मिथ्या शब्दः अपन्नववचनः वर्तते। अस्माभिः जगत् मिथ्या दृश्यत्वात् इति यदा अनुमानप्रयोगः क्रियते तत्र मिथ्या शब्दः अनिर्वचनीयतावचनः। अत्र अस्मिन् वाक्ये मिथ्या शब्दस्य अपन्नुतिः इत्यर्थः। अध्यासो नास्ति इति अभिप्रायः। मिथ्या शब्दः अपन्नववचनः एतदुक्तं भवति। एतावत्पर्यन्तं यदुक्तं तस्य सारांशः पूर्वपक्षस्य क्रोडीकरणम् एकेन वाक्येन क्रियते, संगृह्य उच्यते, संक्षेपेण उच्यते। किमुच्यते? अध्यासः भेदाग्रहेण व्याप्तः, तद्विरुद्धश्च इह अस्ति भेदग्रहः, सः भेदाग्रहं निवर्तयन् तद्व्याप्तम् अध्यासम् अपि निवर्तयति इति। इदं तात्पर्यं पश्यन्तु। अध्यासः भेदाग्रहेण व्याप्तः। पश्यन्तु, यत्र यत्र अध्यासः तत्र तत्र भेद अग्रहः। इदानीम् इयं शुक्तिः इति अस्माकं यदा भ्रमो भवति, पुरोवर्तिनि पदार्थे रजतं इदं रजतम् इति यदा अस्माकं भ्रमो भवति, पुरोवर्तिनि शुक्तिकायां रजतत्वं यदा अस्माभिरारोप्यते तादृशं स्थलं पश्यन्तु, सः एकः अध्यासः। रज्जुसर्पाध्यासः, तत्र इदमी शुक्तिकायां रजतस्य अध्यासः। तत्स्थले पश्यन्तु किं भवति? पुरोवर्तिपदार्थः रजतं न इति भेदः अस्माभिः गृहीतो वा? न गृहीतः। पुरोवर्तिपदार्थः रजतं न इति यदि मम ग्रहणं स्यात् तर्हि तत्र आरोपः अध्यासः भवेद् वा? न भवेत्। किन्तु कदा आरोपः भवति? भेदो न गृहीतः चेदेव अध्यासो भवति। यत्र यत्र अध्यासः तत्र तत्र भेदाग्रहः इति एका व्याप्तिः वर्तते, एकः नियमः अस्ति। सर्वम् अपि अध्यासस्य स्थलं भवन्तः चिन्तयन्तु। भेदग्रहः अस्ति चेत् अध्यासो न भवति, यतोहि नियमः यत्र यत्र अध्यासः तत्र तत्र भेदाग्रहः। इदानीं प्रथमे पाठे मया इदमुक्तमासीत्। किमित्युक्ते यत्र यत्र धूमः तत्र तत्र वह्निः इति एका व्याप्तिर्वर्तते। अत्र धूमः व्याप्यः भवति, वह्निः व्यापको भवति। तद्वत् प्रकृते यत्र यत्र अध्यासः तत्र तत्र भेदाग्रहः इति यदा मया व्याप्तिरुच्यते तदानीम् अध्यासः व्याप्यः, भेदाग्रहः व्यापकः इति अस्माभिर्ज्ञातव्यं। तदेव उक्तम्, अध्यासः भेदाग्रहेण व्याप्तः, धूमः वह्निना व्याप्तः इतिवत् अध्यासः भेदाग्रहेण व्याप्तः इदं जातम्। तद्विरुद्धश्च अस्ति इह भेदग्रहः इत्युक्ते व्यापकं नास्ति। का व्याप्तिः? यत्र यत्र व्याप्यं तत्र तत्र व्यापकं, यत्र यत्र धूमः तत्र तत्र वह्निः, यत्र यत्र अध्यासः तत्र तत्र भेदाग्रहः।
व्यापकं नास्ति चेत् व्याप्यमपि न भवति, वह्निर्नास्ति चेत् धूमोऽपि न भवति, भेदाग्रहः नास्ति चेत् अध्यासोऽपि न भवति इति अनया पंक्त्या उच्यते। एतदुक्तं भवति अध्यासो भेदाग्रहेण व्याप्तः तद्विरुद्धश्च अस्ति इह भेदग्रहः। प्रकृते भेदग्रहः वर्तते। कयोः भेदग्रहः? आत्मानात्मनोः। अनात्मानः के इति वयं जानीमः। देहेन्द्रिय बुद्धिमनो विषयाः सर्वे अनात्मानः। एतेषां सर्वेषाम् आत्मसकाशात् भेदः अस्माभिः गृहीतो वर्तते। तर्हि अस्माकं भेदग्रहः एव वर्तते, व्यापकं नास्ति, व्यापकं भेदाग्रहः। तद्विरुद्धः भेदग्रहः प्रकृते वर्तते। सः किं करोति? सः भेदग्रहः भेदाग्रहं निवर्तयन् व्यापकं निवर्तयति। अतः किं करोति? तद्व्याप्तम् अध्यासम् अपि निवर्तयति। भेदाग्रहो नास्ति चेत् अध्यासोऽपि न भवति इति अर्थः पंक्तेः। एतदुक्तं भवति अध्यासो भेदाग्रहेण व्याप्तः तद्विरुद्धश्च अस्ति इह भेदग्रहः सः भेदाग्रहं निवर्तयन् तद्व्याप्तम् अध्यासम् अपि निवर्तयति इति एतावत्पर्यन्तं पूर्वपक्षः वर्तते। तथापि इत्यारभ्य सिद्धान्तः वक्तव्यः अस्ति। एतावत्पर्यन्तं किमुक्तम्? आत्मानात्मनोः भेदः गृहीतः अस्ति, तस्मात् आत्मानात्मनोः धर्मिणोः अध्यासो न भवति। धर्मिणोः अध्यासो न भवति चेत् तद्धर्माणामपि अध्यासो न भवति। अतः अध्यासः मिथ्या, अध्यासः न संभवति इति एतावत्पर्यन्तं पूर्वपक्षः कृतः। तथापि इत्यारभ्य सिद्धान्तग्रन्थः आरभ्यते। इत्युक्ते अध्यासः संभवति इति सिद्धान्तिना प्रतिपादनीयम्। पूर्वपक्षः अध्यासो न संभवति इति, सिद्धान्तः अध्यासः संभवति। कथं संभवति इति युक्त्या उपपादनीयं वर्तते। पश्यन्तु, मिथ्या इति भवितुं युक्तं यद्यपि तथापि इति योजना। प्रायः कस्याञ्चित् कक्षायाम् अस्माभिः इदं पठितमासीत्। समाधानग्रन्थे तथापि इति पठितम् इति कृत्वा शङ्काग्रन्थे यद्यपि इति अध्याहर्तव्यम्। तदेव पुनः स्मारयन्ति भामतीकाराः। मिथ्येति भवितुं युक्तं यद्यपि तथापि इति योजना। पश्यन्तु, योजना इति पदमस्ति खलु, तद् शास्त्रीयं पदम् इदं। कदाचित् बालपाठः यदा क्रियते तदानीं काव्यादिकं पठामः। श्लोकं पठित्वा अनन्तरम् अस्माभिः किं क्रियते? अन्वयः क्रियते। किन्तु शास्त्रदृष्ट्या सः अन्वयः न, सा योजना। अन्वयः इत्युक्ते उपस्थितानां पदार्थानाम् अन्वयः भवति। पदानाम् एकस्मिन् क्रमेण पदानां स्थापनं क्रियते खलु, सा योजना इति उच्यते। शास्त्रीयभाषा सा। लोके बालानां बोधाय अस्माभिः अन्वयः इति उच्यतां, तत्र क्लेशो नास्ति। किन्तु अतः एतादृशस्थले तत् स्पष्टीकर्तव्यम् इति मया किञ्चित् उक्तम्। मिथ्येति भवितुं युक्तं यद्यपि तथापि इति योजना। इदमत्र आपूतम्। अत्र अयम् अभिसन्धिः, अयम् आशयः वर्तते सिद्धान्तिना। पूर्वपक्षस्य मुख्या युक्तिः का इत्युक्ते आत्मानात्मनोः भेदः सम्यक् गृहीतः अस्ति। देहः आत्मा न इति सम्यक् ज्ञायते, इन्द्रियम् आत्मा न इति स्पष्टप्रतिपत्तिरस्ति। आत्मानात्मनोः भेदः सम्प्रतिपन्नः वर्तते इति पूर्वपक्षिणा साधितं खलु। तद्विषये सिद्धान्ती वदति इदं विप्रतिपन्नं वर्तते। भेदः सम्यक् गृहीतः इत्यस्य कोऽर्थः? यादृशम् आत्मतत्त्वं श्रुत्या स्मृत्या इतिहासेषु पुराणेषु प्रसिद्धमस्ति, तादृशम् आत्मतत्त्वम् अस्माभिः सम्यक् गृहीतमस्ति वा इति प्रश्नः प्रथमतः सिद्धान्तिना क्रियते। अस्माकम् अहम् इत्याकारकः अनुभवः वर्तते। सः अनुभवः अस्तु नाम, किन्तु सः अनुभवः आत्मतत्त्वम् अवगाहते वा इति किञ्चित् चिन्तनीयम्। आत्मतत्त्वं कीदृशं प्रसिद्धमस्ति? नित्यशुद्धबुद्धमुक्तस्वभावम् आत्मतत्त्वं प्रसिद्धमस्ति। एतादृशम् आत्मतत्त्वम् अस्माकं यः अहमनुभवः तत्र विषयीक्रियते वा न क्रियते इति अस्माकं रीतिः बोधनस्य। पश्यन्तु, पङ्क्तिं पठामि।
इदमत्र आपूतम् भवेदेतदेवं यदि अहम् इति अनुभवे आत्मतत्त्वं प्रकाशेत न तु एतदस्ति। पश्यन्तु, इयं शैली। भवेदेतदेवं, पूर्वपक्षिणा यथा उक्तं तथा भवेत्। कदा भवेत्? यदि अहम् इति अनुभवे आत्मतत्त्वं प्रकाशेत। आत्मतत्त्वं यदि अस्माभिः सम्यक् गृहीतमस्ति तर्हि पूर्वपक्षिणा यदुक्तं तत् तथैव अस्तु नाम। किन्तु तदेव नास्ति प्रथमतः। न तु एतदस्ति। न तु एतदस्ति इत्युक्ते अहम् इत्याकारके अनुभवे आत्मतत्त्वं प्रकाशते वा इत्युक्ते न प्रकाशते। किमर्थं न प्रकाशते इत्युक्ते आत्मतत्त्वं कीदृशम् इति एकया समीचीनया पङ्क्त्या भामतीकाराः वदन्ति। तथा हि समस्त उपाधि अनवच्छिन्न अनंत आनंद चैतन्यैकरसम् उदासीनम् एकम् अद्वितीयम् आत्मतत्त्वं श्रुति स्मृति इतिहास पुराणेषु गीयते। आत्मा शास्त्रैकगम्यः इति अस्मत् सिद्धान्तः। श्रुत्या स्मृत्या इतिहासेन पुराणेन च आत्मतत्त्वं प्रसिद्ध्यति इति वक्तव्यम्। कीदृशम् आत्मतत्त्वं प्रसिद्ध्यति? समस्त उपाधि अनवच्छिन्न इत्युक्ते निरवच्छिन्नम् आत्मतत्त्वं प्रसिद्ध्यति। तच्च पुनः कीदृशं वर्तते? अनन्तं वर्तते, त्रिविध परिच्छेद शून्यं वर्तते। पुनः कीदृशम्? आनन्दस्वरूपं सुखस्वरूपं वर्तते। चैतन्यैकरसम् इत्युक्ते ज्ञानघनं वर्तते। उदासीनम् इत्युक्ते अपरिणामि नित्यं कूटस्थ नित्यं वर्तते। एकम् अद्वितीयम् आत्मतत्त्वं श्रुति स्मृति इतिहास पुराणेषु गीयते। एतादृशम् आत्मतत्त्वम् अहम् इत्याकारके अनुभवे अस्माभिः विषयीक्रियते वा इत्युक्ते न क्रियते। कुतः? अस्माभिः तु किञ्चित् देशावच्छेदेन एव आत्मतत्त्वं विषयीक्रियते। अहम् इहैव अस्मि सदने जानानः इति अस्माकं प्रतीतिः। श्रुत्या कीदृशम् आत्मतत्त्वम् उच्यते? व्यापकम् आत्मस्वरूपम् उच्यते। अस्माभिः आत्मा किं व्यापकत्वेन विषयीक्रियते उत प्रादेशिकत्वेन विषयीक्रियते? प्रादेशिकत्वेन विषयीक्रियते। तर्हि यादृशम् आत्मतत्त्वं शास्त्रेण प्रसिद्ध्यति तादृशम् आत्मतत्त्वम् अहम् इत्याकारके अनुभवे न विषयीक्रियते। तर्हि अस्माकम् अहम् इति अनुभवः आत्मतत्त्वम् अवगाहते इति वक्तुं शक्यते वा? न वक्तुं शक्यते। अस्माकम् अहम् इत्याकारकः अनुभवः भ्रान्तिरिति वक्तव्यम् इति आशयः। किन्तु एतदुपरि पूर्वपक्षिणा किञ्चित् उक्तमासीत्। अस्माभिः तत्कालेऽपि प्रश्नः कृतः, उपनिषदा यादृशम् आत्मतत्त्वम् उच्यते तादृशं तु न विषयीक्रियते खलु इत्युक्ते पूर्वपक्षिणा तत्काले किमुक्तं? न हि आगमाः सहस्रमपि घटं पठयितुमीशते इति तेन उक्तमासीत्। अहम् इत्याकारकः सार्वजनीनः अनुभवः वर्तते। तादृश अनुभवसिद्धः आत्मा उपनिषद्भिः अन्यथयितुं शक्यते वा? नैव शक्यते। तादृशस्थले किं कर्तव्यम् इति पूर्वपक्षिणा वयम् उपदिष्टाः। किं तेन उपदिष्टम् इत्युक्ते उपनिषदाम् उपचरितार्थत्वं भवतु, गौणार्थता स्वीक्रियताम्। प्रत्यक्षस्य प्राबल्यं वर्तते। सर्वैः प्राणिभिर्मात्रेण एतादृशमेव आत्मतत्त्वं विषयीक्रियते। उपनिषदा अन्यथा उच्यते इत्युक्ते उपनिषदामेव प्रत्यक्ष अविरुद्धः अर्थः वर्णनीयः इति पूर्वपक्षी अस्माकं कृते उपदेशं कृतवान् आसीत्। तत् सः प्रश्नः पुनर्व्यायाति। अहमिदानीं किं वदन्नस्मि? श्रुत्या यादृशमात्मतत्त्वं निरूप्यते तादृशं तु अहम् इत्याकारके अनुभवे न विषयो भवति इत्युक्ते पूर्वपक्षिणां सः प्रश्नः पुनरायाति। भो, उपनिषत् किं वा वदतु, सार्वजनीनः एकः अनुभवः अस्ति खलु। तर्हि प्रत्यक्षेण श्रुतेः बाधो भवति। श्रुत्या प्रत्यक्षस्य बाधो भवति इति कथनापेक्षया प्रत्यक्षेण श्रुतेः बाधो भवति। श्रुतेः अत्यन्तः बाधः कर्तुं न शक्यते इति कृत्वा श्रुतेः औपचारिकः कश्चिदर्थः उच्यताम् इति तेन उपदिष्टमासीत्। तद्विषये का गतिः इत्युक्ते भामतीकाराः स्वकीयं मतम् उद्घाटयन्ति। पश्यन्तु, इतः परम् एकः शास्त्रीयः विचारः आरभ्यते। प्रमाणयोः विरोधे बलाबल विचारः कर्तव्यः। सः कीदृशः? पूर्वपक्षिणा उक्तं श्रुत्या प्रत्यक्ष आगमयोर्विरोधे सति
प्रत्यक्षमेव बलवत् न आगमः। अतः प्रत्यक्षानुसारेण आगमस्य अर्थो वक्तव्यः इति पूर्वपक्षिणा उक्तमासीत्। किन्तु भामतीकाराः स्वकीयं मतम् उपस्थापयन्ति यत्र श्रुत्या प्रत्यक्षागमयोः विरोधे सति आगमस्यैव बलवत्वं श्रुतिरेव प्रत्यक्षादिभ्यः बलीयसी। कुतः? तात्पर्यवत्वात् इति। तात्पर्यवती श्रुतिः प्रत्यक्षादिभ्यः प्रबला इति भामतीकाराणां मतम् अस्माभिः सिद्धान्तलेशसङ्ग्रहादिग्रन्थेषु पठितं स्यात्। तस्य मतस्य मूलभूता भामती अत्रैव आरभ्यते। श्रुतेस्तात्पर्यं निर्णीतमस्ति। यस्य वाक्यस्य तात्पर्यं निर्णीतमस्ति, यस्मिन् अर्थे वाक्यस्य तात्पर्यमस्ति, स एव अर्थः वाक्येन बोधनीयः। तस्य अन्यादृशम् अर्थवर्णनं केनापि कर्तुं न शक्यते इति बोधयितुम् अग्रिमा पङ्क्तिः। समीचीना पङ्क्तिरस्ति, समन्वयः अपि किञ्चित् क्लिष्टः अस्ति, वयं प्रयत्नं कुर्मः। तथा हि समस्त उपाध्यनवच्छिन्न अनंत आनंद चैतन्यैकरसम् उदासीनम् एकम् अद्वितीयम् आत्मतत्त्वं श्रुतिस्मृतीतिहास पुराणेषु गीयते। न च एतानि उपक्रम परामर्श उपसंहारैः क्रियासमभिहारेण ईदृगात्मतत्त्वम् अभिदधति तत्पराणि सन्ति शक्यानि शक्रेणापि उपचरितार्थानि कर्तुम्। शक्रेणापि एतानि उपचरितार्थानि कर्तुं न शक्यानि इति योजना। शक्रेण नाम इन्द्रेण। इन्द्रः आगत्य एतेषाम् अन्यार्थवर्णनं कर्तुं शक्नोति वा? सोऽपि कर्तुं न शक्नोति। शक्रेणापि एतादृशानां वाक्यानाम् अन्यादृशम् अर्थवर्णनम् एतेषां गौणार्थपरत्वं वक्तुं न शक्यते। कुतः न शक्यते? तत्पराणि सन्ति। तात्पर्यं गृहीतमस्ति, तत्परत्वं तेषां वाक्यानां निश्चितम् अस्ति इति कृत्वा। कथं तात्पर्यं निर्णीतम् इत्युक्ते विस्तरेण एतत् वयं समन्वयाधिकरणे पठिष्यामः। इदानीं तु तात्पर्यग्राहकानि कानिचित् लिङ्गानि अत्र स्मार्यन्ते भामतीकारैः। पश्यन्तु, उपक्रम परामर्श उपसंहारैः इति पदमस्ति। तत्र आदौ इदं जानन्तु, प्रसिद्धा कारिका वर्तते। उपक्रमोपसंहारौ अभ्यासः अपूर्वता फलम् अर्थवादोपपत्ती च लिङ्गं तात्पर्यनिर्णये इति तात्पर्यग्राहकलिङ्गानां संग्राहकः श्लोकः वर्तते। तत्र प्रथमं तात्पर्यग्राहकं लिङ्गं किम्? उपक्रमोपसंहारयोः एकवाक्यत्वम्। तदेव अत्र सूचितम्, उपक्रम परामर्श उपसंहारैः इति। अत्र एकं पदं नूतनम् अस्ति, परामर्शः इति मध्ये निर्देशः। उपक्रमः नाम आदौ निर्देशः, परामर्शो नाम मध्ये निर्देशः, उपसंहारः नाम अन्ते निर्देशः। यस्मिन् वस्तुनि तात्पर्यं वर्तते तदेव वस्तु आदौ मध्ये अन्ते च पुनः पुनः उच्यते इति लौकिकन्यायः कश्चित्। किञ्च यस्मिन् वस्तुनि तात्पर्यं वर्तते तदेव पुनः पुनः अभ्यस्यते अस्माभिः। अभ्यासरूपमेकं तात्पर्यलिङ्गमस्ति। तद्भामतीकारैः सूचितं क्रियासमभिहारेण इति। क्रियासमभिहारः नाम पौनः पुण्यम्। अनेन अभ्यासरूपं तात्पर्यलिङ्गम् अपि एतादृशे आत्मतत्त्वे एव उपनिषदां तात्पर्यमस्ति इत्यत्र ज्ञापकं लिङ्गं भवति। पश्यन्तु, एतानि उपक्रम उपसंहारैः क्रियासमभिहारेण ईदृगात्मतत्त्वम् अभिदधति। एतादृशम् आत्मतत्त्वं प्रतिपादयन्ति, उपपादयन्ति। कीदृशम् इत्युक्ते प्राक्तनं वाक्यं स्मर्तव्यं। समस्त उपाध्यनवच्छिन्न अनन्त आनन्द चैतन्यैकरस उदासीनम् एकम् अद्वितीय आत्मतत्त्वं। तादृशे आत्मतत्त्वे एव एतेषां तात्पर्यज्ञापकत्वं वर्तते। उपक्रम परामर्श उपसंहारैः क्रियासमभिहारेण ईदृगात्मतत्त्वम् अभिदधति तत्पराणि सन्ति एतानि शक्रेणापि उपचरितार्थानि कर्तुं न शक्यन्ते इति योजनां कृत्वा अस्माभिः अर्थः ज्ञातव्यः अस्ति। इदानीम् अग्रिमं वाक्यं प्रसिद्धं वाक्यम्। अभ्यासे हि भूयस्त्वमर्थस्य भवति।
अभ्यासस्य क्रियासमभिहारस्य पौनः पुण्यं यत् उक्तं तस्य तात्पर्यज्ञापकत्वं क्व सिद्धम् इत्युक्ते भामतीकाराः यास्काचार्याणां वचनं स्मारयितुम् इच्छन्ति। यास्काचार्यैः नियुक्ते एतादृशं वचनं कृतम् अस्ति। अभ्यासे हि भूयांसम् अर्थं मन्यन्ते इति निरुक्तवचनमस्ति। तस्यैव अर्थतः अनुवादः भामतीकारैः कृतः। अभ्यासे हि भूयस्त्वमर्थस्य भवति। तत्र उदाहरणं यथा अहो दर्शनीया अहो दर्शनीया इति। दर्शनीया इत्युक्ते सुन्दरी इति ज्ञायते। तर्हि एकवारं दर्शनीया इत्युक्तं चेत् इयं सुन्दरी वर्तते इति अवगन्तुं शक्यते। किन्तु अहो दर्शनीया इति अभ्यासः क्रियते चेत् सौन्दर्यातिशयः अवगन्तुं शक्यते। अर्थस्य भूयस्त्वं भवति। पश्यन्तु, अभ्यासे हि भूयस्त्वम् अर्थस्य भवति। यथा अहो दर्शनीया न न्यूनत्वम्। अभ्यासे सति न्यूनत्वं कदापि न भवति। प्रागेव उपचरितत्वम् इति पुनरपि श्रद्धेयः अंशः आगतः। प्रागेव इति निपातसमुदायस्य किमुत इत्यर्थः। किमुत उपचरितार्थत्वम् इति अभिप्रायः। पश्यन्तु, अभ्यासः अस्तु वा मा वा, अभ्यासे सति अर्थस्य भूयस्त्वं भवति। अभ्यासो नास्ति चेत् न्यूनत्वं भवति। इत्युक्ते कदाचित् अर्थः भूयान् वर्तते, कदाचित् अल्पः वर्तते। किन्तु उपचरितार्थत्वम् इत्युक्ते अर्थः नास्ति एव इति स्थितिः। यत्र अभ्यासः अस्ति तत्र अर्थस्य भूयस्त्वं भवति, न्यूनत्वं न भवति। न्यूनत्वं न भवति तर्हि नास्ति एव इति वक्तुं शक्यते वा? किमुत उपचरितार्थत्वम् इति अभिप्रायः। कौमुदिकन्यायेन अत्र अर्थो नास्ति, गौणार्थः कश्चित् वक्तव्यः, औपचारिकः अर्थः वक्तव्यः इति नैव स्वीकर्तव्यम्। अभ्यासे हि भूयस्त्वमर्थस्य भवति। यथा अहो दर्शनीया इति न न्यूनत्वं, प्रागेव उपचरितत्वम्। इदानीं पश्यन्तु, अस्माकम् अहम् इत्याकारकः अनुभवः कीदृशः? अहम् अनुभवस्तु प्रादेशिकम् अनेकविध शोकदुःखादि प्रपञ्चोपप्लुतम् आत्मानम् आदर्शयन् कथम् आत्मतत्त्वगोचरः कथं वा अनुपप्लवः इति। अस्माकम् अहम् इति अनुभवः कीदृशः? प्रादेशिकम् आत्मानं विषयीकरोति। सुखदुःखाभ्याम् अभिभूतम् आत्मानं विषयीकरोति। एतादृशः अहम् अनुभवः आत्मतत्त्वम् अवगाहते इति वक्तुं शक्यते वा? नैव वक्तुं शक्यते। अयम् अहम् अनुभवः अबाधितः, अबाधितम् अर्थं विषयीकरोति इति वक्तुं शक्यते वा? नैव वक्तुं शक्यते। तदेव उक्तम्, अहम् अनुभवस्तु प्रादेशिकम् अनेकविध शोकदुःखादि प्रपञ्चोपप्लुतं, शोकदुःखादि प्रपञ्च विशिष्टमात्मानमेव विषयीकरोति। अतः आत्मतत्त्वं विषयीकरोति इति वक्तुं न शक्यते। एतादृशम् आत्मानम् आदर्शयन् इत्युक्ते विषयीकुर्वन् कथम् आत्मतत्त्वगोचरः, सः कथम् आत्मतत्त्वगोचरो भवति? सः आत्मतत्त्वगोचरो नैव भवति खलु। कथं वा अनुपप्लवः, कथं वा अयम् अबाधितः स्यात्? अवश्यमेव सः बाधितः स्यात् इति अभिप्रायः अस्ति। अहमनुभवस्तु प्रादेशिकम् अनेकविध शोकदुःखादि प्रपञ्चोपप्लुतम् आत्मानम् आदर्शयन् कथम् आत्मतत्त्वगोचरः कथं वा अनुपप्लवः इति। एतावत्पर्यन्तं किं ज्ञापितम् इत्युक्ते, उपनिषद्भिः पूर्वोक्तरीत्या आत्मतत्त्वं प्रतिपाद्यते। तस्याः उपनिषदः तात्पर्यं निर्णीतं वर्तते। तर्हि तात्पर्यवती श्रुतिः सा प्रत्यक्षादिभ्यः प्रबला भवति। तर्हि द्वयोः प्रमाणयोः विरोधे सति यदा बलाबलविचारः क्रियते तदानीं तात्पर्यवती श्रुतिः प्रत्यक्षादिभ्यः प्रबला इति कृत्वा श्रुत्या प्रत्यक्षस्य बाधः क्रियते। किं न क्रियते? प्रत्यक्ष अविरोधाय श्रुत्यर्थः एव अन्यथा वर्ण्यते वा? तन्न क्रियते। श्रुत्या प्रत्यक्षस्य बाधः क्रियते। अयम् एव उचितः पन्थाः इति एतावत्पर्यन्तं सिद्धान्तिना प्रतिपादितम्। इतः परं पूर्वपक्षी किं कुर्यादित्युक्ते, प्रत्यक्षस्यैव श्रुत्यपेक्षया बलवत्वम् अस्ति इति वक्तुं मीमांसा न्यायं किञ्चित्
स्वीकरोति किञ्चित् मीमांसान्यायम् आश्रित्य प्रत्यक्षस्यैव एतन्यायानुसारेण श्रुत्यपेक्षया बलवत्वं भवति। अतः श्रुतेः एव प्रत्यक्ष अविरुद्धः अर्थः वक्तव्यः। श्रुतेरेव औपचारिकः गौणः अर्थः कश्चित् वक्तव्यः इति पूर्वपक्षी निरूपयिष्यति। तं भावं श्वः वयं कक्षायां पश्यामः। एतावत्पर्यन्तं यत् उक्तमस्ति तद्विषये कोऽपि संशयः, प्रश्नः, अनुपपत्तिः, विप्रतिपत्तिः भवतामस्ति चेत् संकोचं विना प्रष्टुं शक्नुवन्ति। आयोजकाः सर्वेषाम् अवकाशं कल्पयन्तु इति प्रार्थयामि। एकं हैंड रेज दृश्यते। तत्र वेदविज्ञानगुरुकुलीयाः सन्ति खलु? आचार्याः नमो नमः। पुष्कराचार्याः, इदम् अत्र आकुतम् इत्यस्य आकुतम् इति पदस्य कः अर्थः? आकूतम् इति अस्ति, दीर्घः अस्ति, आकुतम् इति नास्ति। आकूतम् इत्युक्ते अनेन अभिप्रायेण इदं वचनं निर्मितम् अस्ति। अयम् अत्र अभिसन्धिः, इदमत्र तात्पर्यम्। किमस्ति इत्युक्ते भाष्ये पङ्क्तिः अनन्तरम् आगच्छति, तत् प्राक् एव पूर्वपक्षस्य खण्डनं कृत्वा भामतीकाराः वक्तुमिच्छन्ति। तर्हि इदमत्र आकूतम् इत्युक्ते अनेन अभिप्रायेण अग्रे भाष्यकाराः तद्वदन्ति इति वक्तुं तादृशः प्रयोगः अस्ति। इदमत्र तात्पर्यम्, अयम् आशयः इति। धन्यवादः आचार्य, नमो नमः। नमस्ते महोदय। अविद्या एका इति भामतिकारेण उक्तः। यदि एवं सति अविद्या एका एव, कुतः द्वितीया विद्याया सचिवस्य इदं सृष्टम् अभवत् इति प्रश्नः। एवम् अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतः इति मङ्गले वर्तते। तद्व्याख्यानावसरे भामतीमतं किम् इति मया उक्तमासीत्। भामतीकाराणां मते एका एव अविद्या वर्तते। तर्हि तैः अविद्या द्वितयम् इति पदप्रयोगः केन अभिप्रायेण कृतः इत्युक्ते एका एव अविद्या वर्तते, तया अविद्यया भ्रमाः जायन्ते खलु। पूर्वभ्रमजन्यः यः संस्कारः वर्तते सोऽपि अविद्या कार्यत्वात् अविद्या इति पदेन व्यपदेष्टुं शक्यते। अयं गौणः प्रयोगः। उदाहरणार्थम् आयुर्वै घृतम् इति प्रयोगः अस्ति। आयुर्वै घृतम्, आयुः घृतमेव। अस्य कोऽर्थः? घृतम् आयुषः वर्धतम् इति कृत्वा घृते आयुष्त्वं विवक्षितम् इति उच्यते। अयं गौणप्रयोगः। आयुः घृतं न भवति इति वयं जानीमः। घृतम् अन्यत्, आयुः अन्यत् इति ज्ञात्वापि आयुर्वै घृतम् इति केन अभिप्रायेण? आयुषः कारणं घृतम् इति कृत्वा आयुर्घृतम् इति यथा गौणप्रयोगः, तद्वदेव पूर्वभ्रमजन्यसंस्कारः अविद्याकार्यम् इति कृत्वा अविद्या इति गौणः प्रयोगः कर्तुं शक्यते इति तस्य उत्तरं। द्वितीय प्रश्नः, बृहत्त्वात् ब्रह्मणत्वम् इति कस्मिन् पुराणे वर्तते इति प्रश्नः अस्ति वर्कशीट् मध्ये। एवं विष्णुपुराणे अर्थः न अवगतः। नाम तद् वचनं भामतीकारैः उदाहृतं वर्तते। तत्र रेफरेन्स् किं, कस्मात् ग्रन्थात् उदाहृतम् इत्युक्ते विष्णुपुराणात् उदाहृतं वर्तते। बृहत्त्वं नाम व्यापकत्वं, ब्रह्मणत्वं नाम देहादीनां परिणमयितृत्वम् इति। एतद्वयमपि आत्मनि वर्तते। व्यापकत्वम् अपि वर्तते, देहादीनां परिणमयितृत्वम् अपि आत्मनि वर्तते इति कृत्वा आत्मैव ब्रह्म इति उच्यते इति तस्य वचनस्य अर्थः। भामतिनिबद्धस्य प्रमाणिकं किं व्याख्यानं? कल्पतरुः। कल्पतरुः, धन्यवादः। अस्माभिः यत् पुस्तकं दत्तं तत्र तद्व्याख्यानमस्ति, वेदान्तकल्पतरुः इति। नमस्ते आचार्य। नमस्ते।
क्रियासमभिहारः एतद्वाक्यं पुनरेकवारं विवृणोतु। एवम् एवं पश्यन्तु, श्रुति इतिहास पुराणेषु कीदृशम् आत्मतत्त्वं निरूप्यते इति प्राक्तने वाक्ये उक्तमस्ति। एतदुपरि पूर्वपक्षिणा वक्तुं शक्यते, श्रुत्या यथा कथञ्चित् निरूपणं क्रियतां नाम, किन्तु सार्वजनीनः अहमनुभवः वर्तते खलु, तर्हि श्रुत्या कथं तस्य अपलापः कर्तुं शक्यते। अतः श्रुतेरेव औपचारिकः अर्थः उच्यताम् इति पूर्वपक्षग्रन्थः अस्माभिः प्राक् पठितः आसीत्। अहं तत्रत्यं वाक्यं वदामि। न च अहम् इति सर्वजनीन स्फुटतर अहमनुभव समर्थितः आत्मा देहेन्द्रियादि व्यतिरिक्तः शक्यः उपनिषदां सहस्रैरपि अन्यथयितुम् अनुभव विरोधात्। तर्हि अनुभव विरुद्धमर्थं श्रुत्या बोध्यते, अनुभव विरुद्धः अर्थः श्रुत्या बोध्यते चेत् श्रुतिरप्रामाणिकी इति वक्तव्यम् इति पूर्वपक्षः कर्तुं शक्येत। तस्य उत्तरं वक्तुं सा पङ्क्तिरारब्धा, श्रुतेस्तात्पर्यं निर्णीतं वर्तते, उपनिषदां तत्परत्वम् अद्वैतात्मपरत्वं निर्णीतं वर्तते। कथं निर्णीतम् इति विस्तरेण समन्वयाधिकरणे द्रष्टव्यम्। इदानीं तु तात्पर्यग्राहकलिङ्गैः एतादृशे आत्मनि श्रुतेस्तात्पर्यम् अस्ति इति निर्णीतं वर्तते। तर्हि निर्णीततात्पर्यकस्य श्रुतिवाक्यस्य शक्रेणापि अन्यथा नयनं कर्तुं न शक्यते इति पङ्क्तेरर्थः। तत्र तात्पर्यज्ञापकानि कानिचित् गृहीतानि पङ्क्तौ उपक्रम परामर्श उपसंहारैः इत्युक्ते उपक्रमे वर्तते तादृशमेव आत्मतत्त्वम् अद्वितीयात्मतत्त्वं, परामर्शे इत्युक्ते उपनिषदां मध्ये अपि एतादृशस्यैव आत्मनः निरूपणम् अस्ति, अन्ते उपसंहारेपि एतादृशस्यैव आत्मनः निरूपणम् अस्ति। क्रियासमभिहारः इत्युक्ते पौनः पुण्यम् अभ्यासः इत्यर्थः। तर्हि तस्यापि तात्पर्यज्ञापकत्वं वर्तते। तर्हि एतादृशैः तात्पर्यग्राहकैः लिङ्गैः पूर्वोक्ते आत्मतत्त्वे तात्पर्यम् अस्ति इति निर्णीतं चेत् तस्य निर्णीततात्पर्यकस्य वाक्यस्य अन्यथानयनम् इन्द्रेणापि कर्तुं न शक्यते इति पङ्क्तेरर्थः। तत्र इदं वाक्यं निरुक्तात् एवं यास्काचार्यस्य निरुक्तग्रन्थात् इदं वाक्यम् एवम् अहं वदामि तद्विषये। अत्र भामत्याम् एका पङ्क्तिरस्ति, अभ्यासे हि भूयस्त्वम् अर्थस्य भवति। इदं भामती वचनमेव, किन्तु अयं निरुक्तवचनस्य अर्थतः अनुवादः, शब्दतः अनुवादो नास्ति, अर्थतः अनुवादः अस्ति। निरुक्ते वचनं वर्तते अभ्यासे हि भूयांसम् अर्थं मन्यन्ते इति निरुक्तवचनं स्मारयितुम् इच्छन्तः भामतीकाराः एतादृशं वचनं प्रणीतवन्तः। धन्यवादः। सम्प्रति तत्र यत्र अध्यासः उभाभ्यां मिलित्वा उच्यते इति भाति, अतः न श्रूयते। अध्यासः भेदाग्र हरि ओम् अर्चना पृच्छ्यताम्। तत्र यत्र अध्यासः तत्र भेदाग्रहः इति व्याप्तिरुक्ता खलु आचार्य। यदि भेदग्रहो भवति तर्हि अध्यासो न भवति इति सिद्धं भवति, किन्तु रक्तस्फटिकस्थले यद्यपि भेदग्रहः विद्यते तथापि अध्यासो भवति इति कृत्वा व्याप्तिभङ्गो भवति इत्येव वक्तुं शक्यते खलु। सम्यक् पश्यन्तु, प्रश्नः कः? यत्र यत्र अध्यासः तत्र तत्र भेदाग्रहः इति व्याप्तिः वर्तते। यत्र यत्र अध्यासः तत्र तत्र भेदाग्रहः इति व्याप्तिर्वर्तते। तर्हि भेदाग्रहः नास्ति चेत्
अध्यासोऽपि न भवेत् इति अस्ति। इदानीं किं जातम् इत्युक्ते रक्तस्फटिकस्थले भेदग्रहः अस्ति, रक्तस्फटिकस्थले भेदग्रहः अस्ति, तथापि कुसुमगतं रक्तत्वं स्फटिकगततया प्रतीयते। तर्हि अस्याः व्याप्तेः अस्य नियमस्य तत्रैव भङ्गो भवति खलु इति प्रश्नः अस्ति। अस्य शास्त्रीयम् उत्तरम् अहं वदामि। यया प्रश्नः कृतः अस्ति तया प्रायः अवगन्तुं शक्येत। यदि तत्र भेदग्रहः अस्ति तर्हि जपाकुसुमम् अपि सन्निकृष्टं स्फटिकम् अपि सन्निकृष्टम् इति स्थितिः, तदानीमेव भेदग्रहः सम्भाव्यते। तर्हि तादृशस्थले अनिर्वचनीयख्यातिवादः अस्माभिः नाङ्गीक्रियते। आरोप्य सन्निकर्षस्थले अन्यथा ख्यातिरेव इति नियमं भवत्यः जानन्ति। यदि तु तत्र आरोप्यम् असन्निकृष्टं तर्हि भेदग्रहः नास्ति, तस्मात् अध्यासो भवितुम् अर्हति इति भाति। आम् आचार्य, अवगतम्। तर्हि अत्र अध्यासशब्दः ख्यातिमनुसृत्य उक्तः वा पूर्वग्रन्थे? एवम् अस्माभिः इत्युक्ते सिद्धान्तग्रन्थः यदा चलति तदानीम् अस्माकं ख्यातिमनुसृत्यैव व्यवहारः कर्तव्यः। इतोपि समीचीनम् उत्तरं किमपि अस्ति वा इति ज्ञात्वा अहं श्वः वदिष्यामि। एवम् गोविन्दराव महोदय पृच्छतु। आचार्यः अत्र अध्यासो भेदग्रहेण व्याप्तः, भेद अग्रहेण व्याप्तः, भेद अग्रहेण व्याप्तः, तद्विरुद्धः यश्चाति भेदग्रहः इह अस्ति इति अत्र प्रकृतस्थले इत्युक्ते आत्मानात्मनोः अध्यासः विचार्यते खलु। अस्मिन् स्थले भेदग्रहः अस्ति। इह इति पदस्य अत्र प्रकृते अत्र इत्युक्ते कुत्र? दार्ष्टान्तिके। दार्ष्टान्तिकं किम्? आत्मानात्मनोरध्यासो भवति न वा इति खलु चर्चा। तर्हि अस्मिन् स्थले आत्मानात्मनोः भेदग्रहः अस्ति इति। अत्र प्रकृतस्थले आत्मानात्मनोः भेदग्रहः अस्ति इति। धन्यवादः आचार्य। कैमुतिकन्यायस्य विषये परिचयः अपेक्षितः इति। श्वः कैमुतिकन्यायस्य विषये उदाहरणम् उक्त्वा श्वः तद्वदामि। अनुपप्लवशब्दस्य अर्थः कः इति। अनुपप्लवः अबाधितः। पश्यन्तु तत्र कल्पतरुं पश्यामः चेत् उपप्लवः विपर्यासः, विपर्यासः नास्ति चेत् अनुपप्लवः। विपर्यासः इत्युक्ते किं? संशयः विपर्ययः इति तर्कसङ्ग्रहे अस्ति खलु। भ्रमज्ञानम् अयथार्थानुभवस्त्रिविधः संशयः विपर्ययः तर्कभेदात्। तत्र यः विपर्ययः अस्ति तदभाववति तत्प्रकारकत्वम् इति नैयायिकानां भाषा। बाधितार्थविषयकज्ञानम् इति अस्मदीया भाषा। अत्र तु अबाधितार्थविषयकज्ञानं भवति वा न भवति इति। अनुपप्लवः अबाधितः अयम् अनुभवः इति कथं? बाधित एव अयम् अनुभवः इति अभिप्रायः। अन्तिमः प्रश्नः। योजनाशब्दस्य कः अर्थः? पदानां क्रमेण संयोजनम्। यदेव पश्यन्तु बालानां पाठे यदा काव्यादिकं पठामः, वागर्थाविव सम्पृक्तौ इत्यादि पठामः, तदानीम् अन्वयं कुर्मः खलु। अन्वयं करोतु अथवा अन्वयः क्रियते इत्यादि प्रयोगाः इदानीं प्रचलिताः सन्ति। किन्तु वस्तुतः योजनां करोतु, योजना का इति तत्र पृष्टव्यं। पदानां क्रमेण यत् स्थापनं वर्तते तत् सा योजना इत्युच्यते। पदार्थानां क्रमेण उपस्थितानां पदार्थानां यः क्रमः सः अन्वयः इति। उपस्थितानां पदार्थानां परस्परं सम्बन्धः एव अन्वयः इति शास्त्रीयशैली। अतः प्राचीनग्रन्थेषु तु योजना इत्येव लभ्यते, अर्वाचीनग्रन्थेषु अन्वयः इत्यपि कदाचित् स्यात्।